विगतसप्ताहे अस्मदीय त्रिज्यातिथिना प्रतिपादितमासीत् यत् संस्कृतं हि धर्म जाति लिङ्गादिभेदान् विहाय विशेषमानुकस्य भाषा स्यात्। इदमेव तथ्यं प्रमाणीक्रियते केरलराज्येन अन्यतमवृत्तान्तेन। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। वडगरं निकषा विलयपल्ली नाम्नी मुस्लिम बहुला एका वसतिरस्ति। मयण्णूरपि एतादृशी एव अपरैका निकटस्था वसतिः। अत्र मुस्लिमानां मयण्णूर् मप्पिल विद्यालये पञ्चमकक्षातः आरभ्य संस्कृतम् अध्याप्यते। भारतीय संस्कृतेः अभिन्नाङ्गभूतां संस्कृतभाषाम् अध्येतुं विद्यालयमेनम् आगच्छत्सु छात्रेषु मुस्लिम समुदायिनाम् आधिक्यमस्ति। अध्ययनवर्षस्य समारम्भे सर्वे छात्राः संस्कृतं प्रति आमन्त्रणं करोमि। तदवसरे बन्ना फातिमा सन्देहं विना संस्कृतपठने संस्कृतकक्षायां भागवति। बहवः छात्राः संस्कृत स्कालर्शिप् परीक्षायां तथा संस्कृत कलोत्सवमध्ये अङ्गीकारं प्राप्तवन्तः। केवलं स्वकीयमेव संस्कृताध्ययनम् अभिलक्ष्य न हि तेन सन्तुष्टा। इतरबालेभ्योऽपि संस्कृतानन्दघनम् उपपादयितुं सा कृतप्रयत्ना। अध्ययनकालावधौ एव सा अन्यानपि संस्कृतं शिक्षयितुं प्रयतते। आशास्ते च यदायत्यां सा अधिकाधिकछात्रान् अधिगमिष्यति। स्त्रीपुरुष समञ्जसत्वेनैव समूहस्य ओलिम्पिक्स् मेडल् द्वारा दिवाकर्माख्य साक्षिमानि इत्यादयाः स्त्रीजनाः भारतस्य नवप्रतीक्षाः अभवन्। स्वसन्तानस्य रक्षार्थं जीवत्यागं कृतवती मातरमस्कृत्य अस्माभिः श्रुतं यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवता। संस्कृतं जटिलम् इति प्रतिपाद्य यदा नानाजनाः संस्कृतं प्रति विमुखाः लक्ष्यन्ते तदा बेन्ना फातिमा समानां विद्यार्थिनां संस्कृताभिरुचिः नूनम् उत्साहकरी प्रतीयते। अस्माकं समृद्धपरम्पराणां क्षमताभिज्ञानाय प्रवर्तमानाः एवंविधप्रयासाः नूनं देववाणी संस्कृतानुरागेभ्यः प्रेरणाकराः सिद्धाः।